तर्ये नमः ॐ सौभाग्यवत् त्रिलोक्यै नमः मोहनाधीशाय नमः सर्वैश्वर्यपिण्यै नमः सर्वसंक्षिप्भिन्नै नमः ैश्वर्यै नमः ॐ शिवायै नमः ॐ अनगकुसुमा न्यै नमः ॐ परमायै नमः पद्मरागकरीटिन्यै नमः ॐ सौगन्धन्यै नमः सरिद्वेन्यै नमः देवतायै नमः ॐ कैवल्यरेखायै नमः ॐ वशिन्यै नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वमातृकायै नमः ॐ विष्णुस्वश्रेयसे नमः ॐ ॐ सर्वसम्पत्प्रदायिन्यै नमः ॐ किं कर्यै नमः ॐ मात्रे नमः ॐ गीर्वाण्यै ॐ स्वाधिस्थानसमाश्रयाय नमः अनाहताब्जनिलयाय नमः विशुद्धस्थलसंस्थितायै नमः ॐ अष्टत्रिंशत्कलामूर्यै नमः ॐ शुषुम्नायै नमः ॐ चारुमध्यमायै नमः ॐ योगेश्वर्ये नमः ॐ मुनिद्येया दुर्भुजायै नमः ॐ चन्द्रचूडायै नमः ॐ पुरानागमरूपिण्यै नमः ॐकाराधये नमः ॐ महाविद्यायै नमः ॐ पञ्चप्रणवरूपिण्यै ैश्वर्ये नमः ॐ भूतमय्यै नमः ॐ पञ्चाशद्वर्णरूपिण्यै नमः ॐ ष नमः ॐ कामाक्षै नमः ॐ दशमातृकाय शक्यै नमः ॐ तरुण्यै ॐ लक्ष्यै ॐ त्रिपुरभैरव्यै ॐ शाभाव्यै नमः ॐ सच्चिदानन्दाय रूपिण्ये नमः ॐ माङ्गल्यदायिन्ये नमः ॐ मान्यायै नमः ॐ सर्वमङ्गलाकारिण्ये नमः ॐ योगलक्ष्मी नमः ॐ भोगलक्ष्मी

मन्वितायै नमः इति श्रीबालात्रिपुरसुन्दरी अष्टोत्तरशतनामावलि